अस्तु अन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य तत्र प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य षट्त्रिंशः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः जातः। तत्र आम्, उमायाः सप्तदश नामानि अस्माभिः पठितानि। शिवानी भवानी रुद्राणि शर्वाणि सर्वमङ्गला अपर्णा पार्वता पार्वती दुर्गा मृडानी चण्डिकाम्बिका एवम् इति सप्तत्रिंशः एषः श्लोकः पठितः। षट्त्रिंशः च एषः पाठः सम्पन्नः। इदानीं सप्तत्रिंशः पाठः अस्माकं क्रमे आरब्धो भवति। किञ्च शिवपार्वत्योः पुत्रः गणेशः, तस्य अष्टौ नामानि इदानीं पठ्यन्ते। किञ्च सप्तत्रिंशस्य पाठस्य आरम्भः भवति इति उक्तमेव। आम्, अस्तु। विनायको विघ्नराज, हा, विनायको विघ्नराज त्वयि मातुरगणाधिपाः अप्येकदन्तहेरम्ब लम्बोदरगजाननाः इति। अत्र विनायकादीनि नामानि गणेशस्य सन्ति। तर्हि एतां व्याख्याम् अनुसरन्तः किञ्चित् चिन्तनं कुर्मः। विनायकः एतस्य विषये किमुच्यते? विनयति। वि उपसर्गपूर्वकः अणीय प्रापणे इति भवति खलु धातुः। अणोनः इत्यनेन णकारस्य मकारः भवति। अतः वि नि विपूर्वकात् नि धातोः अणुल् प्रत्यय अणुल् त्रिचौ इत्यनेन कर्तृर्थे अणुल् प्रत्ययः भवति। अणुलः वु अवशिष्यते। युवोरनाकौ इत्यनेन अकादेशो भवति। अचोण्यणिति सूत्रेण नि इत्यत्र यः ईकारः तस्य वृद्धिः जायते। स्थानेन्तरतमः इति परिभाषया सः वृद्धिवर्णः ऐकारः एव भवति, आकारो वा औकारो वा न भवति। अतः वि नै अक आयादेशः विनाय अक विनायक, ततः विभक्तिकार्ये कृते विनायकः इति प्रयोगः सिद्धः भवति। ततः अपरः अपि कश्चन प्रकारः दृश्यते। विशिष्टो नायकः इति वा। तथा चेत् नायकः शब्दः पृथक् साधनीयः। नै नी धातोः अणुल् प्रत्ययं कृत्वा विशिष्टार्थे वि इति शब्दः स्वीकरणीयः। वि एतस्य बहवः अर्थाः भवन्ति, विशिष्टार्थोऽपि तत्र अस्ति एव।
तर्हि सः नायकः अस्ति एव न वा? तर्हि नायकः एतस्य वस्तुतः व्युत्पत्तिलभ्यार्थः कः? प्रापयति यः सः नायकः। हम्म? कुत्र प्रापयति? यतः णीय प्रापणे इति धातुः अस्ति खलु। कुत्र प्रापयति इति चेत् लक्ष्यं प्रापयति। लक्ष्यं लक्ष्यस्य प्राप्तिं कारयति। हम्म? तर्हि लक्ष्यप्राप्तिः का भवति? लक्ष्यप्राप्तिः अस्माकं पुरुषार्थचतुष्टये मोक्षस्य प्राप्तिः इति भावः। विगतो नायकः नियन्ता अस्य इति वा एवमपि विग्रहः कृतः दृश्यते। बहुविधप्रकारेण तत्र विग्रहाः दृश्यन्ते। यथा यथं सङ्गतिः कर्तुं शक्यते। विगतः नायकः, तत्र नायकशब्दस्य नियन्ता इति अर्थः क्रियमाणः वर्तते। तर्हि गतः तु एकः विषयः भवति, नाम गतवान् भूतक्तप्रत्यय। विगतः त्रिवि उपसर्गपूर्वकतया तत्र विगतशब्दस्य बहवः अर्थाः भवन्ति। नाम विशेषेण गतः वा इति वा, अथवा निर्गतः इति वा, प्रभारहितः इत्यपि अर्थः दृश्यते। परन्तु प्रकृते तु अ, नाम तत्र विशेषेण विगतः नाम नास्ति, यस्य नायकः, यस्य नियन्ता कोऽपि नास्ति, यः अजन्मा अस्ति, यस्य जन्म न जायते, सर्वेषाम् अपेक्षया ऊर्ध्वम् अस्ति। हम्म? सः गणेशः, गणानाम् ईशः। पुराणेषु तु तत्र सिम्बालिक् मीनिङ्ग्स् अथवा तत्र विशेषविवक्षया अर्थसमन्वयनं कर्तुं शक्नुमः। वस्तुतः वेदे विनायकः नाम गणपतिः नाम सः एकः ईश्वरः एव, अन्यः न। गणानां त्वा गणपतिगुम् इत्यादि वेदमन्त्रेषु सः गणपतिः परमेश्वरः अस्ति, ईश्वरः अस्ति। पुराणे किञ्चित् कल्पना तत्र क्रियते, आम् तस्य एकं बृहद् उदरम् अस्ति, बृहती शुण्डा अस्ति। तर्हि सः ईश्वरः स्वबृहत् बृहत्या शुण्डया अस्माकं सर्वाणि कर्माणि जिघ्रति, नाम जानाति। तस्य शुण्डा तथा पवर्फुल् अस्ति। सर्वत्र वयं किं किं कुर्वन्तः स्मः इति स ईश्वरः जानाति। अतः तस्य सर्वत्र व्यापकत्वं तस्य बृहती शुण्डा ध्वनयति, प्रकटयति। अपि च सः सर्वस्यापि अस्य प्रपञ्चस्य भारम् अथवा स्थितिं स्व आत्मनि निवेशितवान् अस्ति। अतः सः विशाल उदरकायः, विशालोदरः अस्ति। अस्माकं पापानां पुण्यानां वा सर्वेषामपि क्रियाकलापानां तस्य सविधे पूर्णतया डाटा अस्ति। अतः सः तस्य विशाले उदरे सर्वदा तिष्ठति। अपि च अन्याः रुचिकरकथाः सन्ति पुराणेषु। तत्र गजस्य नाम शिवेन शिरश्छिन्नं गजमुखं स्थापितं, तत्र यथासम्भवं सिम्बालिक् मीनिङ्ग्स् आदाय समन्वयनं कर्तुं शक्नुमः। अन्यथा कथाः मनोरञ्जनाय तु भवन्ति एव। अस्तु भवतु। एवम् एभिः प्रकारैः विनायकशब्दस्य विषये ज्ञातव्यम्। महोदय क्षम्यतां महोदय, अत्र विनयति इति वस्तुतः मूलतः को अर्थः महोदय? विनयति। विशेषेण नयति प्रापयति कुत्र? लक्ष्यं प्रति। लक्ष्यं किम्? धर्मादीनाम् अर्जनं कृत्वा मोक्षप्राप्तिः।
यदि वयं गणपतेः आराधनां कुर्मः, ईश्वरस्य गणपतेः वयं तत्र भक्तिं कुर्मः, तर्हि सः अस्मान् नयति मोक्षं प्रति। वयं तु भ्रान्ताः सन्तः अत्र लोकमागताः स्मः, सत्यं तदेव अस्ति। पुण्यकर्मणां सञ्चये कश्चन काचित् न्यूनता जाता अस्ति, यत् पुनः अस्माभिः जन्म स्वीकर्तुम् आपतितम्। परन्तु पुण्यसञ्चयः अपि कश्चन महान् आसीत्, यत् अस्माभिः मानवजन्म प्राप्तम्। मानवजन्मनि च सः गणपतिः आराध्यः, गणपतिः नाम ईश्वरः, सर्वव्यापकः परमात्मा। तदा सः अस्मान् नयति इतः, यदा समुचितः कालः आगच्छति, समुचितरूपेण नयति तु सर्वान्, दुष्टान् अपि सज्जनान् अपि नीत्वा तर्हि यथा यथं तेषां कर्मफलप्राप्तिं कारयति इति भावः। अस्तु। अस्तु महोदय, धन्यवादः। विघ्नराजः इति, विघ्नराजश्च द्वैमातुरश्च गणाधिपश्च त्रयाणाम् इतरेतरयोगद्वन्द्वः अस्ति। विघ्नराज तत्र उच्यते विघ्नानां राजा इति। अत्र वि उपसर्गपूर्वक हन् धातोः कप्रत्ययान्तः विघ्नशब्दः सिद्ध्यति। अग्रे स्वतन्त्ररूपेण यदा विघ्नशब्दः आगमिष्यति तत्र चर्चा करिष्यते। राजा इत्यत्र तु राज इति धातोः कनिन् प्रत्ययः भवति। कनिन् इति औणादिकः प्रत्ययः भवति, तदपि पृथक्तया यदा चिन्तयिष्यते तत्र विस्तरेण विचारयिष्यते। विघ्नानां राजा षष्ठी समासः, षष्ठी तत्पुरुषः, विघ्नराजन् इति जायते। ततः समासान्तः टच् प्रत्ययः भवति, राजाः सखिभ्यश्टच् इति। तस्य अ अवशिष्यते, टकारस्य चकारस्य च इति संज्ञया लोपेन। ततः विघ्नराजन् अ, टेः इत्यनेन टिलोपः भवति, विघ्न नाम अन् इत्यस्य लोपः भवति, विघ्न टेः इत्यनेन न नस्तद्धिते, नस्तद्धिते नान्तस्य भस्य टेर्लोपः स्यात्, तद्धिते परतः इति तस्य अर्थः। अतः राजन् इत्यत्र विद्यमानस्य अन् इत्यस्य लोपः भवति, विघ्नराज विघ्नराज अकारान्तः शब्दः सिद्धः भवति, विघ्नराजः इति रूपं सिद्धं भवति। अत्रापि किञ्चित् समन्वयन दृष्टिः करणीया। विघ्नानां राजा नाम को अभिप्रायः? विघ्नानां राजा नाम विघ्नाः ये सन्ति तेषु अपि एषः राजते, नाम एषः महाविघ्नभूतः अस्ति इति विवक्षा वा, अथवा कोऽर्थः इति चेत् तथा न। जीवने अथवा सृष्टिक्रमे कुत्रापि ये केऽपि विघ्नाः आगच्छन्ति, तेषु विघ्नेषु अपि एषः राजते, नाम राजदीप्तौ विराजते। अपि च राजा तु सज्जनानामेव, उत्तमानामेव अथवा मङ्गलानामेव राजा भवितुमर्हति इति नास्ति खलु। यथा सामान्यतः लोके पश्यामः, सज्जनाः सन्ति प्रजायां, चोराः दुष्टाः अपि सन्ति। सज्जनानाम् एव सः राजा इति इति तु नास्ति खलु। स चोराणां दुष्टानामपि राजा अस्ति, तेषां दण्डं करोति, सः दण्डं ददाति। एवमेव विघ्नाः यदि सन्ति तेषु अपि सः राजा अस्ति, नियन्त्रणं च करोति स्वराजशक्त्या। नाम विघ्नानाम् अपहरणं करोति, तेषु विघ्नेषु अपि एषः सर्वदा राजते, अतः विघ्नराजः एषः वर्तते इति एवं समन्वयनं करणीयं भवति। द्वैमातुरः इति अग्रिमः शब्दः। द्वयोः मात्रोः अपत्यम्, अस्य द्वे मातरौ स्तः इति पौराणिकी मान्यता।
पौराणिकं गणेशं यदि स्वीकुर्मः तदा उभयथापि समन्वयनम् अत्र भवितुमर्हति। ततः हा द्वयोः मात्रोः अपत्यमिति लौकिकविग्रहः भवति। द्वि ओस् मातृ ओस् इति अलौकिकविग्रहे मातुरुतसङ्ख्या सम्भद्रपूर्वायाः इति तद्धितेषु एकं सूत्रम्। एतेन सूत्रेण अण् इति प्रत्ययः क्रियते, तस्य अ अवशिष्यते। स्वधातु प्रातिपदिकयोः इत्यनेन सुपोः लुक् च भवति, ओस् इत्यनयोः लुक् भवति, स्थितिः लभ्यते। द्विमातृ अण, अणः अ अवशिष्यते। एतेन एकं कार्यम् इतोपि क्रियते, सूत्रेण कार्यद्वयं क्रियते। मातृशब्दे यः ऋकारः अस्ति तस्य ऋकारस्य स्थाने उत्वं क्रियते, नाम उकारादेशः क्रियते। उ अस्ति अण, अतः ऋकारस्य स्थाने यः अण् भवति सः रपरः सन् प्रवर्तते इति कथयति उरण् रपरः इति। अतः आहत्य अत्र मातृ इति शब्दस्य ऋकारस्य स्थाने उर् इति आदेशः जायते। तर्हि द्विमातुर् अण्, अण् णित् अस्ति, अतः आदिवृद्धिः अपि भवति। तद्धितेषु रामादे इत्यनेन द्वि इत्यस्य इकारस्य ऐकारः जायते। द्वैमातुर् द्वैमातुरा, ततः रामशब्दवत् रूपाणि भवन्ति। द्वैमातुरः, द्वैमातुरौ, द्वैमातुराः। के ते द्वे मातरौ अस्य इति चेत् तत् कथयति दुर्गा चामुण्डाभ्यां पादितत्वात् इति। हम्म? दुर्गा स्वयं भगवती सती अथवा पार्वती, तस्याः नामान्तराणि इमानि भवन्ति। चामुण्डा च काचित् माता, ताभ्याम् अस्य पालनं रक्षणं कृतम् इति कथा। इतोपि अस्ति द्वैमातुरत्वम्, इतोपि प्रतिपाद्यते गजमुखतया हस्तिन्याः अपत्यत्वात्। एवं खलु, यत् मूलं मुखमासीत् तत्तु छिन्नं शिवेन। पुनः इदानीं काचित् हस्तिनी कञ्चन गजम् उत्पादितवती, अथवा कश्चन गजः कस्याश्चित् हस्तिन्याः अपत्यमासीत्, तस्याः अपि शरीरस्य कश्चन भागः अस्मिन् अस्ति खलु। अतः एषः अस्य माता एका तर्हि हस्तिनी अपि भवति। यतः हस्तिन्या उत्पादितस्य शरीरस्य कश्चन भागः अस्मिन् अस्ति। ततः गङ्गायाः अपत्यत्वाद् वा, गङ्गायाः अपत्यम् अपि एषः अस्ति, गङ्गापुत्रः अपि भवति। कथं भवति तदर्थं तु पौराणिकप्रसङ्गः द्रष्टव्यः। अहम् अस्मिन् विषये न जानामि। भीष्मः गङ्गापुत्रः इति तु प्रसिद्धः उक्तिः अस्ति। गणेशः अपि अस्ति, कया दृष्ट्या, किं पौराणिकप्रसङ्गं पुरस्कृत्य अस्ति इति तु द्रष्टव्यं मान्यः। भवन्तः जानन्ति चेत् वक्तुं प्रभवन्ति, अन्यथा पुराणानि अत्र द्रष्टव्यानि, शिवपुराणादिकं द्रष्टव्यम्। अस्तु, अग्रिमं नाम भवति गणाधिपः इति। हम्म? तत्र उच्यते गणानां, शिव कुटुम्बे गणाः सन्ति खलु, प्रमथपदवाच्याः, ते पूर्वं पठिताः खलु। नन्द्यादयः गणाः वर्तन्ते, नन्दी, शृङ्गी, भृङ्गी। तेषाम् एषः अधिपः अस्ति, तेषु मुख्यः, तेषां स्वामी अस्ति एषः। गणसङ्ख्याने इति धातोः अच् प्रत्ययादिकं कृत्वा गणशब्दः सिद्धः भवति समूहार्थे। किञ्च अधिपशब्दः तत्र अधि उपसर्गपूर्वकात् पाधातोः कप् प्रत्ययान्तः सिद्धः भवति। तत् सर्वं वयम् अग्रे पठिष्यामः यदा पृथक्तया एते शब्दाः स्वातन्त्र्येण आगच्छन्ति। सामान्यतया अर्थावगमनाय व्युत्पत्तिः उच्यते। तर्हि षष्ठी समासः भवति। शिवपरिवारे ये गणाः वर्तन्ते तेषाम् एषः अधिपः, मुख्यः, स्वामी।
इति भावः। मन्ये स्पष्टः एषः विषयः अस्ति। अग्रे उक्तम् अपि एकदन्तः एकदन्तश्च हेरम्बश्च लम्बोदरश्च गजाननश्च एतेषाम् इतरेतरयोगद्वन्द्वः अस्ति। अनुष्टुपः पादपूर्णाय अपि शब्दः अपि प्रयुक्तः। नाम अस्य विनायकः विघ्नराजः द्वैमातुरः गणाधिपतः गणाधिपः इति नामानि सन्ति। एकदन्तः हेरम्बः लम्बोदरः गजाननः गजाननः इमानि नामानि अपि सन्ति इति। यद्यपि अपि शब्दस्य प्रयोगे अत्र विशेषण तथा बहु प्रयोजनं नास्ति, तथापि कदाचित् पादपूर्त्यर्थं श्लोक निर्माणार्थं क्वचित् तथा अ, शब्दाः स्वीकरणीयाः भवन्ति। अस्तु। आ, एकदन्तः तर्हि पश्यन्तु अत्र कथं विग्रहः कृतः। एको दन्तः अस्य स्कन्देन उत्पाटितदन्तत्वात्। कश्चन स्कन्दः, सः अस्य एकेन एकं दन्तम् उत्पाटितवान्, अतः एकः एव दन्तः अस्य अवशिष्टः। एकशब्दः इणगतौ इति धातोः कन् प्रत्ययेन सिद्ध्यति। उणादि कन् प्रत्ययः क्रियते। अग्रे आगच्छेत् यदि वयम् इतोपि विस्तरेण द्रक्ष्यामः। दन्तशब्दः तु दम् इति धातोः औणादिके तन् प्रत्यये कृते सिद्ध्यति। तदपि अग्रे यथा यथं पठिष्यते। बहुरीहि अत्र अवगन्तव्यः। एकः दन्तः अस्य अथवा यस्य, सः एकदन्तः भवति। स्कन्दः तस्य अग्रजः महोदय। कार्तिकेयः खलु? आम्। कार्तिक आम् आम्। कदाचित् कुस्ती कुर्वन्तौ स्यातां तर्हि स उत्पाटितवान् स्यात्। अस्तु अस्तु, अहं तु हासाय वदामि, परन्तु कथा अस्ति, श्रुता अस्ति, परन्तु पूर्णतया मम स्मरणे नास्ति अधुना किमर्थं कथं कुत्र कति कुत्र कदा उत्पाटितवान् इति। कथा स्यात् अवश्यम्, अस्ति एव। अस्तु। हा, अतः स्कन्दस्वामी, भगवान् स्कन्दस्वामी इति कार्तिकेयस्वामी इति वदन्ति खलु। केरले अय्यप्पा कार्तिकेयस्यैव अवतारभूतः इति मन्यते खलु इति स्मरणमस्ति मम। केरले अय्यप्पस्वामी अस्ति खलु, तस्य प्रसिद्धः देव शबरीमला इत्यत्र। यत्र आसं केरले ततः 100 किलोमीटर् आसीत् कोच्चितः। अस्तु। अत्र नार्थ मध्ये अपि अस्ति। अस्य बहवः अवताराः सन्ति, बहुत्र अवधारणाः सन्ति हिन्दुइसम् मध्ये। नार्थ मध्ये हिमाचले एकः अस्ति बाबा बालकनाथ, अतीव प्रसिद्धः। नाम सः नास्ति, बहु पूरा जातः सः, प्रायः सहस्रादपि द्विसहस्रादपि वर्षेभ्यः पूर्वम् उच्यते तद्विषये। प्रायः समग्रे अपि उत्तरभारते, मध्यभारतं यावदपि तस्य उपासकाः सन्ति। कार्तिकेयस्य अवतारपुरुषः इति मत्वा आयान्ति अत्र। अस्तु। हमीरपुर इति जिल्लायां भवति तस्य देवस्थानम्। अस्तु। अग्रिमनाम अस्ति हेरम्ब इति। तद्विषये कथयतु। हेरम्बते। हे इति अव्ययं नास्ति, ह इति अकारान्तस्य षष्ठ्यन्तमस्ति, क्षन्तव्य सप्तम्यन्तमस्ति, रामे इति वत्। तर्हि को नाम ह इति चेत् तद् कथयति। हः शङ्करे हरौ हंसे रणरोमाश्च वाजिषु इति। नाम एतेषु अर्थेषु ह इति शब्दः भवति। हरार्थे, हंसार्थे, शङ्करार्थे, रणार्थे, रोमार्थे, वाज्यर्थे। वाजी प्राय अश्वः भवति। इति नानार्थरत्नमालाख्ये कोशे उक्तम् अस्ति इति व्याख्याता कथयति। ह शब्दस्य पर्यायशब्दः। तर्हि शङ्करे रम्बते। तर्हि रम्बते नाम कोऽर्थः इति चेत् क्रियापदमस्ति एतत्।
अबिरबि शब्दे इति धातुपाठे लभ्यते। अबि इति ईदित् धातुः अस्ति, ईदित्वात् नुम् भवति, ईदितो नुम् धातोः अम्ब इति जायते। हा, अबि न रबि, धातुः अत्र स्वीकृत, अम्ब अबि इत्यपि अस्ति, परन्तु तत्र रबि इति ग्राह्य। इदितो नुम् धातु इत्यनेन नुमागमः भवति, नकारस्य अनुस्वारः तस्य परसवर्णत्वेन मकारः रम्ब इति जायते, ततः नन्दिग्रहितचादिभ्यो लुणिन्य च इत्यनेन कर्तृर्थे अच प्रत्ययः क्रियते रम्बा इति जायते। तर्हि ह ङि रम्ब उपपदसमासः अत्र उपपदमतिङ् इत्यनेन। ततः अत्र सुपोधातु प्रातिपदिकयोः इत्यनेन ह ङि, अत्र या सप्तमी अस्ति, सप्तम्याः ङि प्रत्ययः अस्ति, तस्य लुक् प्राप्यते, परन्तु तत्पुरुषे कृतिबहुलम् इत्यनेन सप्तम्याः अलुक् भवति, सप्तमी न लुप्यते। अतः गुणः भवति ह इ हे रम्ब, हे रम्ब विभक्तिकार्ये कृते हे रम्ब नाम शिवे रम्बते, नाम शिवः यत्र उपस्थितः वर्तते तस्मिन् सति, शिवे सति सः शब्दं करोति इति भावः। नाम शिवस्य अपत्यम्, अपत्याः अपत्यम् अथवा सन्ततिः अथवा पुत्राः ये भवन्ति ते पितुः पुरतः शब्दं कुर्वन्ति एव खलु। भवान् अन्तः न गच्छतु, अन्यथा युद्धं भविष्यति। मात्रा अहम् अत्र स्थापितः अस्मि, माता स्नानं कुर्वती अस्ति, अतः मया साकं युद्धं करणीयं भवेत्। अतः एतादृशं बहुविधं शब्दं यः शिवस्य पुरतः करोति सः हेरम्बः गजाननः इति भावः। प्रकारान्तरेणापि व्युत्पत्तिः कश्चन स्वामी कथयति। किं कथयति? हे उषिसि, उषिसि, उषिसि वा उषसि वा, उषि तु शब्दः नास्ति प्रायः, उषि उषसि इति भवेत्। उषसि नाम प्रातःकाले, उषः काले रम्भते, शब्दायते, एवं स्वामी अपि कथयति। तत्रापि यथा कथञ्चित् सङ्गतिः वक्तुं शक्या। अग्रिमं नाम अस्ति लम्बोदरः इति, एवं खलु, लम्बोदरगजाननः। तत्र तु सरलमेव, बहुव्रीहिरेव अस्ति, लम्बम् उदरं यस्य सः लम्बोदरः। लम्ब इति लबि धातुः अपि भवति, तस्य नुमादिकं कृत्वा अच् प्रत्ययं कृत्वा लम्बशब्दः सिद्धः भवति। लम्बं नाम दीर्घम् इत्यर्थे। उदर शब्दः कुक्ष्यर्थे प्रसिद्धः एव अस्ति। हम्म, हम्म। उदरम् आश्रयत्वेन अस्य इति, उदरशब्दः नपुंसकलिङ्गे अस्ति खलु। उद उपसर्गपूर्वकात् दृ धातोः अच् प्रत्ययान्तः उदरशब्दः साधितः दृश्यते कल्पद्रुमादिषु, स्टमक् इत्यर्थे। तद् लम्बम् अस्ति यस्य सः लम्बोदरः वर्तते। अन्तिमः शब्दः गजाननः। गजः आननम् अस्य इति कथयति। तर्हि अत्र शङ्का भवति, समग्रः गजः तु आननं नास्ति खलु। गजस्य एकः अवयवः शिरोभागविशेषः एव तस्य आननम् अस्ति खलु। अथवा गजस्य आननम् आननं यस्य सः गजाननः। तर्हि अत्र कथयति किमपि, पश्यन्तु। समुदायशब्दाः अवयवेपि वर्तन्ते इति गजमुखपरो गजशब्दः सम्यक् अस्ति, व्याकरणसिद्धान्त एव एषः। क्वचित् नाम समुदायशब्दाः अवयवार्थे अपि प्रयुज्यन्ते। नाम गजः इति अवयवानां कश्चन समुदायः वर्तते, नाम समग्रं गजशरीरम् इति भावः। क्वचित् अवयवार्थे अपि प्रयुज्यन्ते, तर्हि गजशब्दः गजमुखार्थे अपि प्रयुज्यते। एवं नाम एतत् सर्वं प्रयोगाधीनमेव, लोके तथा प्रयोगाः दृश्यन्ते, अतः प्रयोगानुसारं
व्याकरणव्युत्पत्तिः रच्यते कल्प्यते वा। अतः गजः आननम् अस्य इति यदि विग्रहः क्रियमाणः अस्ति तर्हि प्रकृते तत्र गजशब्दः गजस्य अवयवार्थकः ग्राह्यः इति भावः। प्रकारान्तरेणापि समासः भवितुमर्हति, क्लेशः नास्ति। यथा उत्तरपदलोपिनम् अपि कर्तुं शक्नुमः, यथा उत्तरपदलोपि बहुव्रीहिमपि कर्तुं शक्नुमः, यथा गजाननम् आननं यस्य। गजाननम् आननं यस्य, तर्हि गजानन तत्र आनन इत्यस्य लोपः करणीयः स्यात्। परन्तु तर्हि समासविधानं तु चिन्तनीयं, यतः बहुव्रीहौ उत्तरपदलोपः स्थलद्वये दृश्यते। नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः, अपुत्रः इत्यादीनि तत्र उदाहरणानि। वार्तिकमुक्तं मया एतत् किम् नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः इति। अपि च तत् किम् अपरमपि अस्ति, प्रादिभ्यो धातुजस्य वाच्यो वाच्योत्तरपदलोपः। अतः नयः प्रसङ्गः नास्ति, प्रादिनां च प्रसङ्गः प्रकृते नास्ति, तर्हि कथम् उत्तरपदलोपः बहुव्रीहि विवक्षया वक्तव्यः इति चेत् तर्हि अन्येपि उपायाः सन्ति। यदि तथा व्युत्पत्तिविवक्षिता एव तर्हि मयूरव्यंसकादिगणः अस्ति अस्माकम् एकः, समासेषु स्पेशल् पावर् अस्ति तत्, समासानां पावर्। तत्र वयं किमपि कर्तुं शक्नुमः, परन्तु प्रयोगसिद्धिः जायेत, शिष्टव्यवहारः कृतः स्यात् इति तु अपेक्षितमस्ति। परन्तु तावत् शीर्षासनं न करणीयमिति यदि, तर्हि तदपेक्षया तत्र समुदायानामवयेपि वर्तन्ते इति उक्त्वा गजः आननमस्य इति बहुव्रीहिणापि अत्र समन्वयनं कर्तुं शक्यते इति भावः। इति एषः श्लोकः मान्यः। कश्चन प्रश्नः यदि अद्यतनपाठे उपस्थापनीयः, अन्यथा मङ्गलं कुर्मः। नमस्कारः महोदय, श्रूयते वा? आं श्रूयते महोदय। तत्र लम्बोदरः इति तद्गुण बहुव्रीहिसमासः अस्ति किल, तत्र अपि च गजानन आम् आम् इति किल? आम् अस्तु। बहुव्रीहि एतदेव। महोदय द्वये मातुर् इति हा? इति शब्दे महोदय अन्तिमपङ्क्ति अस्ति महोदय, द्वये मातरौ जां सन्धाव। महोदय कुत्र अस्ति, तस्य को कस्मिन् अर्थः शब्दे? महोदय? द्वये मातरः। द्वैमातुरः। हा, तत्र महोदय एका अन्तिमपङ्क्तिः अस्ति महोदय, पङ्क्तिं पठतु बोल्ड् कृपया। मध्ये पठितं महोदय। पङ्क्तिं पठतु। महोदय अस्माकं पार्श्वे, मम पार्श्वे महोदय नास्ति व्याख्या। अत्र पश्यतु, अहं दर्शयन् अस्मि किञ्चित् खलु फलके। अस्माकं फलके पश्यतु महोदय, अहं तत् दर्शयन् अस्मि खलु। आम् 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 हा, आम् अत्र अत्र महोदय अत्र यत्र बोल्ड् अस्ति न महोदय, द्वये मातुरो हा, अन्तिमपङ्क्ति द्वैमातुरो जरास जरासन् जरासन्धवारणनयोः पुमान्। आम्, द्वैमातुरशब्दः, पुमान्। द्वैमातुरशब्दः यः अस्ति सः जरासन्धस्य कृते अपि उच्यते। जरासन्धः यः कृष्णेन हतः आसीत्, कृष्णेन वा बलरामेन हतः आसीत्, प्रसिद्धः अस्ति खलु महाभारते, सोऽपि जरासन्धः अस्ति। पुनः वारणाननयोः, गजस्य एकं नाम वारणं, वारणः इत्यपि भवति। वारणाननः नाम गजाननः, सः कः, गणपतिः, गणेशः इत्यर्थः। नाम अनयोः द्वयोः अर्थे द्वैमातुरशब्दः प्रयुज्यते इति भावः। वारणाननः गजाननः समानः एव अर्थः। यत् वारणशब्दः गजस्य कृते अपि उच्यते। वारणानां वारणम् इति क्वचित् काव्ये श्रूयते, नाम गजानां वारणम् इत्यर्थः। सम्यक्। अस्तु अस्तु महोदय, आम्। सम्यक् महोदय। जी, तर्हि अद्यतनपाठम् उपसंहरेम किम्? अस्तु। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। एवञ्च
अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमवर्गस्य 37 एषः पाठः अस्माकं क्रमे सम्पन्नः। 38 श्लोकः। अग्रिमे पाठे अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता सर्वेभ्यः भवद्भ्यः नमः। भगवतः श्रीकृष्णस्य जन्मोत्सवस्य स्वतन्त्रतादिवसस्य च शुभकामना। नमः।